ॐ दक्षिणकालिकास्तोत्रम्। ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचारप्रसन्नास्ये नमस्ते शङ्करप्रिये। घोरदृष्टे कोटराक्षी गीतिशब्दप्रसादिनी घुरघोरावरास्पारे नमस्ते चित्तवासिनी। बन्धोकपुष्पशङ्कासे त्रिपुरे भयनाशिनी भाग्योदयसमुत्पन्ने नमस्ते वरवर्णिनी। जय देवी जगद्धात्री त्रिपुराध्ये त्रिदेवते भक्तेभ्यो वरदे देवी महिषग्नी नमोऽस्तु ते। घोरविघ्नविनाशाय कुलाचारसमृद्ध्यते नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकर्णे कलकाञ्ची विभूषिते सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ति काली त्रिपुरभैरवी भिन्नाञ्जय चयप्रख्ये प्रवीणशवसंस्थिते गलच्छोणीधराभि स्मरेनन् सरोरुहे पिनोनन्कुचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखशान्तभिर्नेत्रालिभिर्विराजते सवद्वैकृतोत्तंसे नमस्ते मद्विह्वले। पञ्चाशन्मुण्डघटिता मालालोहितलोहिते नानामणिविशोभाढ्या नमस्ते ब्रह्मसेविते। सवास्ते कृतकेयूरे शङ्खकङ्कणमण्डिते शववक्षः समारूढे नमस्ते विष्णुपूजिते। सवमांसकृतग्रासे शाट्टहासे मुहुर्मुहुः मुखशीघ्रस्मृतामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे शब्ये भैवरप्रदे दन्तुरे च महारौद्रे नमस्ते चण्डनायिके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी त्राहि मां करुणासाद्रे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले मूर्खतां हर मे देवी प्रतिभां जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम् अनधीतागतं विद्यां देहि दक्षिणकालिके। जयं देहि शवामध्ये धनं देहि धनागमे देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रान् दारान् धनं तथा देहान्ते देहि मे मुक्तिं जगन्माता प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी उमा हेमवती कन्या कल्याणी भैरवेश्वरी काली ब्रह्मा च माहेशी कौमारी वैष्णवी तथा वाराही वासवी चण्डी त्वां जगुर्मुनयः सदा। उग्रतारेति तारेति शिवत्येकजटेति च लोकोत्तरेति कालीति गीयसे कृतभीषदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्च दुर्भेदा देवी त्वं कालिका पुरा। एकद्धि त्रिविधा देवी कोटिधानन्तरूपिणी अङ्गाङ्गिकैर्नामभेदै कालिकेति प्रगीयते। शम्भो पञ्चमुखैर्नैव गुणान् वक्तुं न ते क्षमः चापल्ये कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दारान् धनं तथा सर्वकाले सर्वदेशे पाहि दक्षिणकालिके। या सम्पूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्ययो धनं धान्यं तथा पुत्रं लभते नात्र संशयः। ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचारप्रसन्नास्ये नमस्ते शङ्करप्रिये। घोरदृष्टे कोटराक्षी गीतिशब्दप्रसादिनी घुरघोरावरास्पारे नमस्ते चित्तवासिनी। बन्धोकपुष्पशङ्कासे त्रिपुरे भयनाशिनी भाग्योदयसमुत्पन्ने नमस्ते वरवर्णिनी। जय देवी जगद्धात्री त्रिपुराध्ये त्रिदेवते भक्तेभ्यो वरदे देवी महिषग्नी नमोऽस्तु ते। घोरविघ्नविनाशाय कुलाचारसमृद्ध्यते। नमामि वरदे देवी मुण्डमाला विभूषणे रक्तधारा समाकर्णे कलकाञ्ची विभूषिते। सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ति काली त्रिपुरभैरवी भिन्नाञ्जय चयप्रख्ये प्रवीणसवसंस्थिते। गलच्छोणीधराभि स्मरेनन् सरोरुहे पिनोनन्कुचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखशान्तभिर्नेत्रालिभिर्विराजते सवद्वैकृतोत्तंसे नमस्ते मद्विह्वले। पञ्चाशन्मुण्डघटिता मालालोहितलोहिते नानामणिविशोभाढ्या नमस्ते ब्रह्मसेविते। सवास्ति कृतकेयूरे शङ्खकङ्कणमण्डिते शववक्षः समारूढे नमस्ते विष्णुपूजिते। सवमांसकृतग्रासे शाट्टहासे मुहुर्मुहुः मुखशीघ्रस्मृतामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे शब्ये भैवरप्रदे दन्तुरे च महारौद्रे नमस्ते चण्डनायिके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी त्राहि मां करुणासाद्रे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले मूर्खतां हर मे देवी प्रतिभां जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम् अनधीतागतं विद्यां देहि दक्षिणकालिके। जयं देहि शवामध्ये धनं देहि धनागमे देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रान् दारान् धनं तथा देहान्ते देहि मे मुक्तिं जगन्माता प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी उमा हेमवती कन्या कल्याणी भैरवेश्वरी काली ब्रह्मा च माहेशी कौमारी वैष्णवी तथा वाराही वासवी चण्डी त्वां जगुर्मुनयः सदा। उग्रतारेति तारेति शिवत्येकजटेति च लोकोत्तरेति कालीति गीयसे क्रतवे सदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्च दुर्भेदा देवी त्वं कालिका पुरा। एकद्धि त्रिविधा देवी कोटिधानन्तरूपिणी अङ्गाङ्गिकैर्नामभेदै कालिकेति प्रगीयते। शम्भो पञ्चमुखैर्नैव गुणान् वक्तुं न ते क्षमः चापल्ये कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दारान् धनं तथा सर्वकाले सर्वदेशे पाहि दक्षिणकालिके। या सम्पूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्ययो धनं धान्यं तथा पुत्रं लभते नात्र संशयः। ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचारप्रसन्नास्ये नमस्ते शङ्करप्रिये। घोरदृष्टे कोटराक्षी गीतिशब्दप्रसादिनी घुरघोरावरास्पारे नमस्ते चित्तवासिनी। बन्धोकपुष्पशङ्कासे त्रिपुरे भयनाशिनी भाग्योदयसमुत्पन्ने नमस्ते वरवर्णिनि। जय देवी जगद्धात्री त्रिपुराध्ये त्रिदेवते भक्तेभ्यो वरदे देवी महिषग्नि नमोऽस्तु ते। घोरविघ्नविनाशाय कुलाचारसमृद्ध्यते नमामि वरदे देवी मुण्डमाला विभूषणे रक्तधारा समाकर्णे कलकाञ्ची विभूषिते। सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ति काली त्रिपुरभैरवी भिन्नाञ्जय चयप्रख्ये प्रवीणसवसंस्थिते गलच्छोणीधराभि स्मरेनन् सरोरुहे पिनोनन्कुचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखशान्तभिर्नेत्रालिभिर्विराजते सवद्वैकृतोत्तंसे नमस्ते मद्विह्वले। पञ्चाशन्मुण्डघटित मालालोहितलोहिते नानामणिविशोभाढ्या नमस्ते ब्रह्मसेविते। सवास्ति कृतकेयूरे शङ्खकङ्कणमण्डिते शववक्षः समारूढे नमस्ते विष्णुपूजिते। सवमांसकृतग्रासे शाट्टहासे मुहुर्मुहुः मुखशीघ्रस्मृतामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे शब्ये भैवरप्रदे दन्तुरे च महारौद्रे नमस्ते चण्डनायके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी त्राहि मां करुणासाद्रे नमस्ते चण्डनायके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले मूर्खतां हर मे देवी प्रतिभां जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम् अनधीतागतं विद्यां देहि दक्षिणकालिके। जयं देहि शवामध्ये धनं देहि धनागमे देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रान् दारान् धनं तथा देहान्ते देहि मे मुक्तिं जगन्माता प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी उमा हेमवती कन्या कल्याणी भैरवेश्वरी काली ब्रह्मा च माहेशी कौमारी वैष्णवी तथा वाराही वासवी चण्डी त्वां जगुर्मुनयः सदा। उग्रतारेति तारेति शिवत्येकजटेति च लोकोत्तरेति कालीति गीयसे कृतभीषदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्च दुर्भेदा देवी त्वं कालिका पुरा। एकद्धि त्रिविधा देवी कोटिधानन्तरूपिणी अङ्गाङ्गिकैर्नामभेदै कालिकेति प्रगीयते। शम्भो पञ्चमुखैर्नैव गुणान् वक्तुं न ते क्षमः चापल्ये कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दारान् धनं तथा सर्वकाले सर्वदेशे पाहि दक्षिणकालिके। यः सम्पूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्ययो धनं धान्यं तथा पुत्रं लभते नात्र संशयः। ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचारप्रसन्नास्ये नमस्ते शङ्करप्रिये। घोरदृष्टे कोटराक्षी गीतिशब्दप्रसादिनी घुरघोरावरास्पारे नमस्ते चित्तवासिनी। बन्धोकपुष्पशङ्कासे त्रिपुरे भयनाशिनी भाग्योदयसमुत्पन्ने नमस्ते वरवर्णिनि। जय देवी जगद्धात्री त्रिपुराध्ये त्रिदेवते भक्तेभ्यो वरदे देवी महिषग्नि नमोऽस्तु ते। घोरविघ्नविनाशाय कुलाचारसमृद्ध्यते नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकर्णे कलकाञ्ची विभूषिते सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ति काली त्रिपुरभैरवी भिन्नाञ्जय चयप्रख्ये प्रवीणशवसंस्थिते गलच्छोणीधराभि स्मरेनन् सरोरुहे पिनोनन्कुचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखशान्तभिर्नेत्रालिभिर्विराजते सवद्वैकृतोत्तंसे नमस्ते मद्विह्वले। पञ्चाशन्मुण्डघटित मालालोहितलोहिते नानामणिविशोभाढ्या नमस्ते ब्रह्मसेविते। सवास्ति कृतकेयूरे शङ्खकङ्कणमण्डिते शववक्षः समारूढे नमस्ते विष्णुपूजिते। सवमांसकृतग्रासे शाट्टहासे मुहुर्मुहुः मुखशीघ्रस्मृतामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे शब्ये भैवरप्रदे दन्तुरे च महारौद्रे नमस्ते चण्डनायके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी त्राहि मां करुणासाद्रे नमस्ते चण्डनायके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले। मूर्खतां हर मे देवी प्रतिभां जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम्। अनधीतागतं विद्यां देहि दक्षिणकालिके। जयं देहि सभामध्ये धनं देहि धनागमे। देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रान् दारान् धनं तथा। देहान्ते देहि मे मुक्तिं जगन्माता प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी। उमा हेमवती कन्या कल्याणी भैरवेश्वरी। काली ब्रह्मा च माहेशी कौमारी वैष्णवी तथा। वाराही वासवी चण्डी त्वां जगुर्मुनयः सदा। उग्रतारेति तारेति शिवत्येकजटेति च। लोकोत्तरेति कालीति गीयसे क्रतवे सदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका। एकमूर्तिश्च दुर्भेदा देवी त्वं कालिका पुरा। एकद्धि त्रिविधा देवी कोटिधानन्तरूपिणी। अङ्गाङ्गिकैर्नामभेदै कालिकेति प्रगीयते। शम्भो पञ्चमुखैर्नैव गुणान् वक्तुं न ते क्षमः। चापल्ये कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दारान् धनं तथा। सर्वकाले सर्वदेशे पाहि दक्षिणकालिके। यः सम्पूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्ययो। धनं धान्यं तथा पुत्रं लभते नात्र संशयः। ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये। कुलाचारप्रसन्नास्ये नमस्ते शङ्करप्रिये। घोरदृष्टे कोटराक्षी गीतिशब्दप्रसादिनी। घुरघोरावरास्पारे नमस्ते चित्तवासिनी। बन्धोकपुष्पशङ्कासे त्रिपुरे भयनाशिनी। भाग्योदयसमुत्पन्ने नमस्ते वरवर्णिनि। जय देवी जगद्धात्री त्रिपुराध्ये त्रिदेवते। भक्तेभ्यो वरदे देवी महिषग्नि नमोऽस्तु ते। घोरविघ्नविनाशाय कुलाचारसमृद्ध्यते। नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकर्णे कलकाञ्ची विभूषिते। सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ति काली त्रिपुरभैरवी। भिन्नाञ्जय चयप्रख्ये प्रवीणशवसंस्थिते। गलच्छोणीधराभि स्मरेनन् सरोरुहे। पिनोनन्कुचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखशान्तभिर्नेत्रालिभिर्विराजते। सवद्वैकृतोत्तंसे नमस्ते मद्विहवले। पञ्चाशन्मुण्डघटिता मालालोहितलोहिते। नानामणिविशोभाढ्या नमस्ते ब्रह्मसेविते। सवास्ते कृतकेयूरे शङ्खकङ्कणमण्डिते। शववक्षः समारूढे नमस्ते विष्णुपूजिते। सवमांसकृतग्रासे शाट्टहासे मुहुर्मुहुः। मुखशीघ्रस्मृतामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे शव्ये भैवरप्रदे। दन्तुरे च महारौद्रे नमस्ते चण्डनायिके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी। त्राहि मां करुणासाद्रे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले। मूर्खतां हर मे देवी प्रतिभां जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम्। अनधीतागतं विद्यां देहि दक्षिणकालिके। जयं देहि सभामध्ये धनं देहि धनागमे। देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रान् दारान् धनं तथा। देहान्ते देहि मे मुक्तिं जगन्माता प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी। उमा हेमवती कन्या कल्याणी भैरवेश्वरी। काली ब्रह्मा च माहेशी कौमारी वैष्णवी तथा। वाराही वासवी चण्डी त्वां जगुर्मुनयः सदा। उग्रतारेति तारेति शिवत्येकजटेति च। लोकोत्तरेति कालीति गीयसे कृतभीषदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका। एकमूर्तिश्च दुर्भेदा देवी त्वं कालिका पुरा। एकद्धि त्रिविधा देवी कोटिधानन्तरूपिणी। अङ्गाङ्गिकैर्नामभेदै कालिकेति प्रगीयते। शम्भो पञ्चमुखैर्नैव गुणान् वक्तुं न ते क्षमः। चापल्ये कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दारान् धनं तथा। सर्वकाले सर्वदेशे पाहि दक्षिणकालिके। यः सम्पूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्ययो। धनं धान्यं तथा पुत्रं लभते नात्र संशयः। ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचार प्रसन्नास्ये नमस्ते शङ्करप्रिये। घोरदृष्टे कोटराक्षी गीतिशब्दप्रसादिनी घुरघोरावरास्पारे नमस्ते चित्तवासिनी। बन्धोकपुष्पशङ्कासे त्रिपुरे भयनाशिनी भाग्योदयसमुत्पन्ने नमस्ते वरवर्णिनि। जय देवी जगद्धात्री त्रिपुराध्ये त्रिदेवते। भक्तेभ्यो वरदे देवी महिषग्नि नमोऽस्तु ते। घोरविघ्नविनाशाय कुलाचारसमृद्ध्यते नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकर्णे कलकाञ्ची विभूषिते। सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ति काली त्रिपुरभैरवी। भिन्नाञ्जय चयप्रख्ये प्रवीणशवसंस्थिते। गलच्छोणीधराभि स्मरेनन् सरोरुहे। पिनोनन्कुचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखशान्तभिर्नेत्रालिभिर्विराजते। सवद्वैकृतोत्तंसे नमस्ते मद्विह्वले। पञ्चाशन्मुण्डघटिता मालालोहितलोहिते। नानामणिविशोभाढ्या नमस्ते ब्रह्मसेविते। सवास्ति कृतकेयूरे शङ्खकङ्कणमण्डिते। शववक्षः समारूढे नमस्ते विष्णुपूजिते। सवमांसकृतग्रासे शाट्टहासे मुहुर्मुहुः। मुखशीघ्रस्मृतामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे शव्ये भैवरप्रदे। दन्तुरे च महारौद्रे नमस्ते चण्डनायिके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी। त्राहि मां करुणासाद्रे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले। मूर्खतां हर मे देवी प्रतिभां जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम्। अनधीतागतं विद्यां देहि दक्षिणकालिके। जयं देहि शवामध्ये धनं देहि धनागमे। देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रान् दारान् धनं तथा। देहान्ते देहि मे मुक्तिं जगन्माता प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी। उमा हेमवती कन्या कल्याणी भैरवेश्वरी। काली ब्रह्मा च माहेशी कौमारी वैष्णवी तथा। वाराही वासवी चण्डी त्वां जगुर्मुनयः सदा। उग्रतारेति तारेति शिवत्येकजटेति च। लोकोत्तरेति कालीति गीयसे कृतभीषदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका। एकमूर्तिश्च दुर्भेदा देवी त्वं कालिका पुरा। एकद्धि त्रिविधा देवी कोटिधानन्तरूपिणी। अङ्गाङ्गिकैर्नामभेदै कालिकेति प्रगीयते। शम्भो पञ्चमुखैर्नैव गुणान् वक्तुं न ते क्षमः। चापल्ये कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दारान् धनं तथा। सर्वकाले सर्वदेशे पाहि दक्षिणकालिके। या सम्पूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्ययो धनं धान्यं तथा पुत्रं लभते नात्र संशयः। ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचार प्रसन्नास्ये नमस्ते शङ्करप्रिये। घोरदृष्टे कोटराक्षी गीतिशब्दप्रसादिनी घुरघोरावरास्पारे नमस्ते चित्तवासिनी। बन्धोकपुष्पशङ्कासे त्रिपुरे भयनाशिनी भाग्योदयसमुत्पन्ने नमस्ते वरवर्णिनि। जय देवी जगद्धात्री त्रिपुराध्ये त्रिदेवते भक्तेभ्यो वरदे देवी महिषग्नि नमोऽस्तु ते। घोरविघ्नविनाशाय कुलाचारसमृद्ध्यते नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकर्णे कलकाञ्ची विभूषिते सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ति काली त्रिपुरभैरवी भिन्नाञ्जय चयप्रख्ये प्रवीणसवसंस्थिते गलच्छोणीधराभि स्मरेनन् सरोरुहे पिनोनन्कुचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखशान्तभिर्नेत्रालिभिर्विराजते सवद्वैकृतोत्तंसे नमस्ते मद्विह्वले। पञ्चाशन्मुण्डघटिता मालालोहितलोहिते नानामणिविशोभाढ्या नमस्ते ब्रह्मसेविते। सवास्ति कृतकेयूरे शङ्खकङ्कणमण्डिते शववक्षः समारूढे नमस्ते विष्णुपूजिते। सवमांसकृतग्रासे शाट्टहासे मुहुर्मुहुः मुखशीघ्रस्मृतामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे शब्ये भैवरप्रदे दन्तुरे च महारौद्रे नमस्ते चण्डनायिके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी त्राहि मां करुणासाद्रे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले मूर्खतां हर मे देवी प्रतिभां जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम् अनधीतागतं विद्यां देहि दक्षिणकालिके। जयं देहि शवामध्ये धनं देहि धनागमे देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रान् दारान् धनं तथा देहान्ते देहि मे मुक्तिं जगन्माता प्रसीद मे। ॐ मंगला भैरवी दुर्गा कालिका त्रिदशेश्वरी उमा हेमवती कन्या कल्याणी भैरवेश्वरी काली ब्रह्मा च माहेशी कौमारी वैष्णवी तथा वाराही वासवी चण्डी त्वां जगुर्मुनयः सदा। उग्रतारेति तारेति शिवत्येकजटेति च लोकोत्तरेति कालीति गीयसे कृतभीषदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्च दुर्भेदा देवी त्वं कालिका पुरा। एकद्धि त्रिविधा देवी कोटिधानन्तरूपिणी अङ्गाङ्गिकैर्नामभेदै कालिकेति प्रगीयते। शम्भो पञ्चमुखैर्नैव गुणान् वक्तुं न ते क्षमः। चापल्ये कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दारान् धनं तथा। सर्वकाले सर्वदेशे पाहि दक्षिणकालिके। या सम्पूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्ययो धनं धान्यं तथा पुत्रं लभते नात्र संशयः।